जय श्री कृष्ण. घ्या ताई. हा हा. ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षादा नित्यं सि नित्यं. वृत्तं वच्मि सत्यं वच्मि. अवत्वमम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवं शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरत्तात् अवदक्षिणात्तात् अवचोद्ध्वातात् अवधरत्तात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्स चिन्मयः त्वं नन्दस्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितेसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तु जायते सर्वं जगदिदं त्वत्तु तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरोपो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म बुभुर्व स्वरं गणादिपूर्वमुच्चार्य वर्णाति तदनन्तरम् अनुस्वार परतरः अर्धेन दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शब्दरूपं बिन्दुरुत्तरूपं नादसन्धानं संहिता संधिः शेषा गणेशविद्या गणकऋषिः निच्छिद्र गायत्री छन्दः गणपतिदेवता. ओम गण गणपतये नमः. एकदन्ताय विघ्नहे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिङ्गाप्तं रक्तपुष्पे सुपूजितं भक्तानुकपिं देवं जगत्कारणमच्युतम् अविर्भूतं च सृष्टियादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते लंबोदर एकदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः. जय श्री कृष्ण. ओम नमस्ते गणपतये. तमेव प्रत्यक्षं तत्त्वमसि. तमेव केवलं कर्तासि. तमेव केवलं धर्तासि. तमेव केवलं हर्तासि. तमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि. अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्ततिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरोम. गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत् तव मनुस्वरूपं गकारपूर्वरूपम्
अकारो मध्यम रूपम अनुस्वार शांत रूपम बिंदुरुत्तर रूपम नाद संधानम सहिता संधि सैषा गणेश विद्या गणक ऋषि निश्चित गायत्री छंद गणपतिर्देवता ओम गम गणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंती प्रचोदयात्। एकदंतं चतुर्हस्तं पाशम अंकुशधारिणं रमचं वर्धं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च शिष्टादौ प्रकृत पुरुषात्मरम् एवं ध्यायते यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दादा। ओम नमस्ते जय श्री कृष्ण। गणपतये त्वमेव प्रत्यक्षम्। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मासि नित्यम्। ऋतुं वच्मि सत्यं वच्मि अवत्वं माम् अववक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुजानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्वितयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगदन् त्वत्तो जायते स्वरै जगदिदं त्वत्तिष्ठति स्वयं जगदिदं त्वयि लयमेष्यति स्वयं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुदुलसितं तारेण रिद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तमरूपं नादसन्धानं संहितासि सैषा गणेश विद्या गणकऋषिः निर्चद गायत्री छन्दः गणपतिर्देवता ओम गण गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदय च वर्धं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनदेवैः जगत्कारणमुच्यते आविर्भूतैः सदृश सृष्टयादौ प्रकृतिः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमः प्रथमतपते नमस्ते सुलंबोदराय एकदंताय विघ्नाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री गणेशाय नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि
त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालात् कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्वस्वरो गणादिं पूर्व उच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणार्धात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः
त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसीतं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराश्चान्त्यरूपं बिन्दुत्तरूपं नादः सन्धानं संविता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्छ्रुतगायत्री छन्दः गणपतिर्देवता ॐ गण गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। मला म्हणायचंय का सर? हो घ्या ताई. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिवदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्तं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात अवपुरस्तात् अवोत्तरातात अवाधरातात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभुवस्वरो गणादीन् पूर्व उच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दु लसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता ॐ गण गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नो दत्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं हृदयं च वरदं हस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतें च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरायै एकदन्ताय विद्महे वक्र एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। कैमरा ऑन करता है का? कैमरा ऑन नहीं होता है तो बस ठीक है, ज्ञान दादा। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् मादात्मासि नित्यं भूतं वच्मि सत्यं वच्मि अत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि तम प्रत्यक्षं ब्रह्मासि तम ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तो जायते सर्वै जगदं तत्त्व तिष्ठति सर्वं जगदं त्वयि लयमेष्यति सर्वै जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवोऽस्वरम् गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसीतं कारेण रुद्धम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधि सैषा गणेश विद्या गणकः ऋषि निचृद्गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरमूर्ते नमो नमः। जय श्री कृष्ण दादा। जय श्री कृष्ण ताई। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि
तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यम् वृत्तं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुजानमशिष्यम् अपश्चातात् अपुरस्तात् उत्तरातात् दक्षिणातात् चौधार्तात् धातारातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वान्मयस्तं चिन्मयः त्वं नन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दनित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं विज्ञानमयो त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगति तत्त्वो जायते सर्वं जगति तत्त्वो तिष्ठति सर्वं जगति त्वयि प्रलयमेष्यति सर्वं जगति त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरम् अर्धेन्दुललितं तारेण रुद्धम् एतत् तव मनरूपम् गकार पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार चित्तरूपम् बिन्दुरुत्तरूपम् नादः सन्धानं सहिता सन्धिः सैषा श्री गणेश विद्या गणक ऋषिः निश्चित गायत्री छन्दः गणपति देवता ओम गंगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्ताय चतुरस्तं पाशं कुर्शन्धारिणं हृदयं च वरदं हस्तबिभ्राणमुषकध्वजनं रक्तं लम्बोदर शुपकर्णकं रक्तवाससं रक्तगन्धलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिं देवं जगत्कारमुच्युतम् आविर्भूतं च सृष्ट्यादे प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यः स योगी योगिनां वरः नमो नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदरे एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वं माम् वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तरातात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्ततिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वाराः परतराः अर्धेन दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराच्चात्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निचुत गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्।
एकदन्तं चतुर्हस्तं मूषकधारणं हृदं च वरदं हस्तौ बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वृक्षवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतश्च सृष्टादौ प्रकृतेर्पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनो वरः। नमो व्रातपतये नमो गणपतये नमः प्रथम पतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री जय श्री कृष्ण दादा। ओम नमस्ते गणपते त्वमेव प्रत्यक्ष तत्त्वमसि त्वमेव केवल कर्तासि त्वमेव केवल धर्तासि त्वमेव केवल हर्तासि त्वमेव सर्व खलिदं ब्रह्मासि त्वं साक्षात्मासि नित्यम् वृत्तं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवं शिष्यम् अवपश्चातात् अवपुरस्तात् उत्तरार्तात् अवदक्षिणार्तात् अवचोधार्तात् अवधरार्तात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाग्मय त्वं चिन्मयस्त्वं तन् आनन्दमय त्वम् आनन्दमयस्त्वं ब्रह्मामयं त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वतिष्ठति सर्वजगदिदं त्वयि लयमेष्यति सर्वजगदिदं त्वयि प्रत्येति त्वं भूमिरापो निलो नभः त्वं चात्वारि वाक्प्रदानि त्वं गुणत्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकं त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं तं रुद्रस्तं तम् इन्द्रस्तं तम् अग्निस्तं तं वायुस्तं तं सूर्यमास्तं तं चन्द्रमास्तं ब्रह्मा भूर्भुवस्वरूपं गणादि पूर्वमुच्चार्यं वर्णादि तदनन्तरम् अनुस्वार परम्परः अर्धेन्दुलुसितं तारेण वृत्तम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार पश्चात् रूपं बिन्दुरूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकृषिः विश्रुत गायत्री छन्दः गणपति देवता ओम गण गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं गदचवर्दं हस्तिबृंहानं मुषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुपूजितं भक्तानुकम्पिं देवं जगत्कारकम् अच्युतम् अविर्भूतोच्च सृष्टोदो प्रकृते पुरुषात् परमम् एवं ध्यायन्ति यो नित्यं स योगी योगिना वरः। नमो व्रातप्रतये नमो गणपतये नमो प्रथम पतये नमस्तुते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दादा। जय श्री कृष्ण। ओम ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विन्दं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ब्रूतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वयि चिन्मय त्वमानन्दमयस्त्वं ब्रह्मय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वयि ज्ञानमयो विज्ञानमयोऽसि
सर्वै जगदिदं तत्त्वो जायते सर्वै जगदिदं तत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेषति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चाय वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः शैषा गणेश विद्या गणक ऋषिः निचरुद् गायत्री छन्दा श्री महागणपतिर्देवता गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्ते चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वर्णं हस्तैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पः कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देव जगत्तारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदथर्वशीर्षयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेदते स महापापात् प्रमुच्यते सायमधीयाणो दिवस्कृतं पापं नाशयति प्रातरधीयाणो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीयाणोपविघ्नो भवति धर्मार्थ काम मोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रवर्तनादयं काममधीते तन्तमेन साधयेत् अनेन गणपतिमभिष्यन्ति स वाङ्मी भवति चतुर्थ्यामंशण जप्ति स विद्यावान् भवति इत्यथर्वं वाक्यं ब्रह्मद्याचरणविद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशवान् भवति स मेधावान् भवति यो मोदसहस्रेण यजति स वैङ्कितफलमवाप्नोति यस्सा च समिद्भिर्यजति स सर्वल्लभते स सर्वल्लभते अष्टो ब्राह्मणाः सम्यग्रहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वा जप्त्वा सिद्धो मन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु स वीर्यकर्वावहै तेजस्विनावधीतमस्तु मा विद्वेषावहै ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैः सुषुवांसस्तनुभिः वेशें देवहीतं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तर्षयो